संस्कृतस्य प्रवहति देवोऽपि संस्कृतं कथयति। श्री सीतारामचन्द्राभ्यां नमः। श्रीमद्वाल्मीकीय रामायणम् अयोध्याकाण्डं नवमः सर्गः। कुब्जा के कुचक्र से कैकेयी का कोप भवन में प्रवेश। एवमुक्ता तु कैकेयी क्रोधेन ज्वलितानना दीर्घमुष्णं विनिश्वस्य मंथरामिदमब्रवीत्। अद्य राममितक्षिप्रं वनं प्रस्थापयाम्यहं यौवराज्येन भरतं क्षिप्रमद्याभिषेचये। इदं त्विदानीं सम्पश्य केनोपायेन साधये भरतः प्राप्नुयाद्राज्यं न तु रामः कथञ्चन। एवमुक्ता तु सा देव्या मंथरा पापदर्शिनी रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत्। हन्तेदानीं प्रपश्यत्वं कैकेयी श्रूयतां वचः यथा ते भरतो राज्यं पुत्रः प्राप्स्यति केवलम्। किन्न स्मरसि कैकेयी स्मरन्ती वा निगूहसे यदुच्यमानमात्मार्थं मत्तस्त्वं श्रोतुमिच्छसि। मयोच्यमानं यदि ते श्रोतुं छन्दो विलासिनी श्रूयतामभिधास्यामि श्रुत्वा चैतद्विधीयताम्। श्रुत्वैवं वचनं तस्या मंथरायास्तु कैकेयी किञ्चिदुत्थाय शयनात् स्वास्तीर्णादिदमब्रवीत्। कथयस्व ममोपायं केनोपायेन मंथरे भरतः प्राप्नुयाद्राज्यं न तु रामः कथञ्चन। एवमुक्ता तदा देव्या मंथरा पापदर्शिनी रामार्थमुपहिंसन्ति कैकेयीमिदमब्रवीत्। पुरा देवासुरे युद्धे सह राजर्षिभिः पतिः अगच्छत्वामुपादाय देवराजस्य साह्यकृत्। दिशमास्थाय कैकेयी दक्षिणां दण्डकान् प्रति वैजयन्तमिति ख्यातं पुरं यत्र तिमिध्वजः सशम्बर इति ख्यातः शतमायो महासुरः ददौ शक्रस्य संग्रामं देवसङ्घैरनिर्जितः। तस्मिन् महति संग्रामे पुरुषान् क्षतविक्षतान् रात्रौ प्रषुप्तान् घ्नन्ति स्म तरसा पास्य राक्षसाः। तत्राकरोन्महायुद्धं राजा दशरथस्तदा असुरैश्च महाबाहुः शस्त्रैश्च शकलीकृतः। अपवाहि यत्त्वया देवी संग्रामान्नष्टचेतनः तत्रापि विक्षतः शस्त्रैः पतिस्ते रक्षितस्त्वया। तुष्टेन तेन दत्तौ ते द्वौ वरौ शुभदर्शने सत्त्वयोक्तः पतिर्देवी यदेच्छेयन्तदा वरम्। गृह्णीयान्तु तदा भरतस्तथेत्युक्तं महात्मना अनभिज्ञा ह्यहं देवी त्वयैव कथितं पुरा। कथयिषा तव तु स्नेहान् मनसा धार्यते मया रामाभिषेकसंभारान् निगृह्य विनिवर्तय। तौ च याचस्व भर्तारं भरतस्याभिषेचनं प्रव्राजनं च रामस्य वर्षाणि च 14 हि वर्षाणि रामे प्रव्राजिते वनं
प्रजाभावगतस्नेहः स्थिरः पुत्रो भविष्यति। क्रोधागारं प्रविश्याद्य क्रुद्धेवाश्वपतेः सुते शेष्वानन्तर्हितायां त्वं भूमौ मलिनवासिनी। मास्मैनं प्रत्युदीक्षेथा मा चैनमभिभाषथाः रुदन्ते पार्थिवं दृष्ट्वा जगत्यां शोकलालसा। दयिता त्वं सदा भर्तुरत्र मे नास्ति संशयः त्वत्कृते च महाराजो विषेदपि हुताशनम्। न त्वां क्रोधयितुं शक्तो न क्रुद्धां प्रत्युदीक्षितुं तव प्रियार्थं राजा तो प्राणानपि परित्यजेत्। न ह्यतिक्रमितुं शक्तस्तव वाक्यं महीपतिः मन्दस्वभावे बुद्ध्यस्व सौभाग्यबलमात्मनः। मणिमुक्ता सुवर्णानि रत्नानि विविधानि च दद्याद्दशरथो राजा मास्मतेषु मनकृथाः। यौ तौ देवासुरे युद्धे वरौ दशरथो ददौ तौ स्मारय महाभागे सोऽर्थो न त्वाक्रमेदति। यदा तु ते वरं दद्यात् स्वयमुत्थाप्य राघवः व्यवस्थाप्य महाराजं त्वमिमं वृणुयावरं। रामप्रव्रजनं दूरं नववर्षाणि पञ्च च भरतः क्रियतां राजा पृथिव्यां पार्थिवर्षभो। 14 वर्षाणि रामे प्रव्राजिते वनं रूढश्चक्रतमूलश्च शेषं स्थास्यति ते सुतः। रामप्रव्राजनं चैव देव्या च स्वतं वरम् एवं सेत्स्यन्ति पुत्रस्य सर्वार्थास्तव कामिनि। एवं प्रव्राजितश्चैव रामो भविष्यति भरतश्च गता मित्रस्तव राजा भविष्यति। येन कालेन रामश्च वनात् प्रत्यागमिष्यति अन्तर्बहिश्च पुत्रस्ते कृतमूलो भविष्यति। सङ्गृहीतमनुष्यश्च सुहृद्भिः साकमात्मवान् प्राप्तकालन्नु मन्येऽहं राजानं वीतसाध्वसा। रामाभिषेकसङ्कल्पान् निगृह्य विनिवर्तय अनर्थमर्थरूपेण ग्राहिता सा ततस्तया। हृष्टा प्रतीता कैकेयी मन्थरामिदमब्रवीत् सा हि वाक्येन कुब्जायाः किशोरीवोत्पथङ्गता। कैकेयी विस्मयं प्राप्य परमदर्शना। प्रज्ञान्तेनावजानामि श्रेष्ठे श्रेष्ठाभिधायिनि। पृथिव्यामसि कुब्जानाम् उत्तमा बुद्धिनिश्चये त्वमेव तु ममार्थेषु नित्ययुक्ता हितैषिणी। नाहं समवबुध्येयं कुब्जे राज्ञश्चिकीर्षितं सन्ति दुःसंस्थिताः कुब्जाः वक्राः परमपापिकाः। त्वं पद्ममिव वातेन सन्नता प्रियदर्शना पुरस्तेऽभिनिविष्टं वै यावत् स्कन्धात् समुन्नतम् अधस्ताच्चोदरं शान्तं सुनाभमिव लज्जितं प्रतिपूर्णं च जघनं सुपेनौ च पयोधरौ। विमलेन्दुसमं वक्त्रम् अहोराजसि मन्थरे जघनं तव निर्मृष्टं रशनादामभूषितं। जङ्घे भृशमुपन्यस्ते पादौ च व्यायतावुभौ त्वमायताभ्यां शक्तिभ्यां मन्थरे क्षौमवासिनी। अग्रतो मम गच्छन्ति राजसेतीव शोभने आसन्याः शम्बरे मायाः सहस्रमसुराधिपे। हृदये ते निविष्टास्ता भूयाश्चान्याः सहस्रशः तदेव स्थगुयद्दीर्घं रथघोणमिवायतं। मतयः क्षत्रविद्याश्च मायाश्चात्र वसन्ति ते। अत्र तेऽहं प्रमोक्ष्यामि मालां कुब्जे हिरण्मयीम्। अभिषिक्ते च भरते राघवे च वनङ्गते
जात्येन च सुवर्णेन सुनिष्टप्तेन सुन्दरी लब्धार्था च प्रतीता च लेपयिष्यामि ते स्थगु मुखे च तिलकं चित्रं जातरूपमयं शुभं कारयिष्यामि ते कुब्जे शुभान्याभरणानि च परिधाय शुभे वस्त्रे देवतेव चरिष्यसि चन्द्रमाह्वयमानेन मुखेन प्रतिमानना गमिष्यसि गतिं मुख्यां गर्वयन्ति द्विषज्जने तवापि कुब्जाः कुब्जायाः सर्वाभरणभूषिताः पादौ परिचरिष्यन्ति यथैव त्वं सदा मम इति प्रशस्यमाना सा कैकेयीमिदमब्रवीत् शयानां शयने शुभ्रे वेद्यामग्निशिखामिव गतोदके सेतुबन्धो न कल्याणि विधीयते उत्तिष्ठ कुरु कल्याणं राजानमनुदर्शय तथा प्रोत्साहिता देवी गत्वा मन्थरया सह क्रोधागारं विशालाक्षी सौभाग्यमदगर्विता अनेकशतसाहस्रं मुक्ताहारं वराङ्गना अवमुच्य वरार्हाणि शुभान्याभरणानि च तदा हेमोपमा तत्र कुब्जा वाक्यवशङ्गता संविश्य भूमौ कैकेयी मन्थरामिदमब्रवीत् इह वा मामृतां कुब्जे नृपाया वेदयिष्यसि वनन्तु राघवे प्राप्ते भरतः प्राप्स्यते क्षितिं सुवर्णेन न मे ह्यर्थो न रत्नैर्न च भोजनैः एष मे जीवितस्यान्तो रामो यद्यभिषिच्यते ततः पुनस्तां महिषीं महीक्षितो वचोभिरत्यर्थमहापराक्रमैः उवाच कुब्जा भरतस्य मातरं हितं वचो राममुपेत्य चाहितं प्रपत्स्यते राज्यमिदं हि राघवो यदि ध्रुवं त्वं ससुता च तप्स्यसे ततो हि कल्याणि यतस्व तत्तथा यथा सुतस्ते भरतोऽभिषेक्ष्यते तथातिविद्धा महिषीति कुब्जया समाहता वागिषुभिर्मुहुर्मुहुः विधाय हस्तौ हृदयेति विस्मिता शशंस कुब्जां कुपिता पुनः पुनः यमस्य वामां विषयं गतामितो निशम्य कुब्जे प्रतिवेदयिष्यसि वनं गते वा सुचिराय राघवे समृद्धकामो भरतो भविष्यति अहं हि नैवास्तरणानि न स्रजो न चन्दनन्नाञ्जनपानभोजनं न किञ्चिदिच्छामि न चेह जीवनं न चेदितो गच्छति राघवो वनम् अथैव मुक्त्वा वचनं सुदारुणं निधाय सर्वाभरणानि भामिनी असंस्कृतामास्तरणेन मेदिनीं तदाधिशिष्ये पतितेव किन्नरी उदीर्णसंरम्भतमो वृतानना तदावमुक्तोत्तममाल्यभूषणा नरेन्द्रपत्नी विमना बभूव सा तमोवृताद्यौरिव मग्नतारका। इत्यार्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे नवमः सर्गः। नमः संस्कृताय।